मनसः स्मरामि गणनाथमुखारविन्दं नेत्रत्रयं मदसुगन्धितगण्डयुग्मं शुण्डश्च रत्नखडमण्डितमेकदन्तं ध्यानेन चिन्तितफलं वितरन्नमीष्णं प्रातस्मरामि गणनाथभुजानशेषान् अब्जादिभिर्विलसितान् लसिताङ्गदैश्च उद्दण्डविघ्नपरिखण्डनचण्डदण्डान् वाञ्छादिकं प्रतिदिनं वरदानदक्षान् प्रातस्मरामि गणनाथविशालदेहं सिन्दूरपुञ्जपरिरञ्जितकान्तिकान्तं मुक्ताफलैर्मणिगणैर्लसितं समन्दात् शिष्टं मुदादयितया किल सिद्धलक्ष्म्या प्रातस्तुवे गणपतिं गजराजराजं मोदप्रमोदसुमुखादिगणैश्च जुष्टं शक्त्यैष्टभिर्विलसितं नतलोकपालं भक्त्यार्तिभज्जनपरं वरदं वरेण्यं प्रातस्मरामि गणनायकनामरूपं लम्बोदरं परमसुन्दरमेकदन्तं सिद्धिप्रदं गजमुखं सुमुखं शरण्यं श्रेयस्करं भुवनमङ्गलमादिदेवं यश्लोकपञ्चमितं पठति प्रभाते भक्त्या गृहीतचरणो गणनायकस्य तस्मै ददाति मुदितो वरदानदक्षा चिन्तामणिर्निखिलचिन्तितमर्थकामम्।